प्रमाणधारा मङ्गलम् यत्सङ्कल्पानुगं वस्तु भूतिस्थित्यादि सर्वदा यत्सङ्कल्पानुगो वस्तु स्वरूपधर्मनिश्चयः यश्च प्रामाण्यनिर्णेता सर्वप्रामाण्यकारणम् सर्वप्रामाण्यधिहेतुः सर्वप्रमाप्रदः प्रमेय स्वामिनारायणं वन्दे यक्षरपुरुषोत्तमम् प्रमाणपुरुषं वन्दे प्रमुखं तं गुरुं हरिम् प्रमाणलक्षणादि नित्योद्भासितबोधत्वान् मानानधीनसिद्धितः मानवश्यं न वैमेयम् अक्षरपरमात्मनोः तत्कृपालब्धप्रज्ञानां ब्रह्मभूतात्मनां तथा सर्वार्थानां समुद्भासान् नैवास्ति मानवश्यता अतो मानात् प्रमेयस्य सिद्धिरिति तु केवलम् बद्धात्मनियतं ज्ञेयं यद्दिवादेषु योज्यते ज्ञानं प्रमात्मकं ज्ञेयं यथावस्थितवस्तुनः यथा शुक्तावियं शुक्ति रजते रजतं तथा अकार्ष्ण्यं वैपरीत्यं च तथैव संशयादिकम् अपाकृत्य विबोधे स्यात् प्रमाणमुपकारकम् अक्षरब्रह्मविज्ञानं सत्यज्ञानादिभिर्गुणैः श्रुतिप्रोक्तदिशा यद्धि विजानीयात् प्रमात्मकम् पराक्षरपरत्वादि गुणैश्च परब्रह्मणः अच्छेद्यादिगुणैश्चैवं ज्ञानं जीवात्मनः प्रमा विशेषैश्वर्यवत्वादि गुणैरीश्वरबोधनम् ब्रह्मनियम्यतादिभिर्गुणैर्मायाविबोधनम् प्रत्यक्षम् आत्मा ज्ञानाविना भावी ज्ञानमात्रविहीनताम् न भजते यतश्चायम् अनादिसंसृतिं गतः अतिव्याप्तिस्तथा व्याप्तिः शून्यत्वं संभवस्य च लक्षणस्य त्रयो दोषा लक्षणज्ञैः प्रकीर्तिताः प्रत्यक्षं द्विविधं ज्ञेयं लौकिकं च ह्यलौकिकम् आद्यमिन्द्रियसापेक्षं बद्धजीवेश्वरात्मनाम् इन्द्रियनिरपेक्षं स्याद् मुक्तानां योगिनां तथा द्वितीयं तत्कृपालब्धम् अक्षरपरमात्मनोः सापेक्षं द्विविधं ज्ञेयं
बाह्यमाभ्यन्तरं तथा समनश्चक्षुरादीनां बाह्यं विषयसङ्गतः बाह्येन्द्रियानपेक्षं यद् अन्तः स्मृत्यादिमानसम् षड्विधकरणापेक्षं तदपि षड्विधं भवेत् संस्कारमात्रजन्यं यज् ज्ञानं स्मरणमुच्यते विषयो नागृहीतोऽत्र गृहीतग्राहिका स्मृतिः पुरेह गुरुणा प्रोक्तम् एवमेवं पुनः पुनः इहैवं भोजिता भूरि रङ्गैः प्रसादिता मुहुः उपविष्ट इहैवं स प्रभाते चलितस्तथा सायङ्काले निशायां च सारङ्गपुरमन्दिरे उपादिशत्सु सिद्धान्तं भक्तचिन्तामणिं तदा नारायणस्वरूपोऽयम् इत्यादिस्मरणं भवेत् आत्मान्तःकरणाढ्यं स्यात् प्रमाणं चक्षुरादिकम् विषयग्राहकाणि स्युरिन्द्रियाणि स्ववृत्तिभिः अनुमानम् अनुहेतुमितिं नित्यं साध्यस्य जायते मितिः तस्मादनुमितिः प्रोक्ता प्रमाणस्थानुमानजा व्याप्त्या नित्यं विशिष्टा स्यात् पक्षधर्मत्वधिष्ठया करणमनुमायां तु परामर्शः प्रकीर्तितः व्याप्तिर्नियतसंसर्गो धूमवह्न्योर्यथा मता समा च विषमा चैव त्रिविधा जायते पुनः आद्यात्वन्वयमात्रा स्याद् द्वितीया व्यतिरेकतः तृतीयो भयरूपा च यथौचित्यं नियोजयेत् प्रमाणं नैव तर्कः स्यात् तत्रानुग्राहकस्तु सः व्यभिचारादिशङ्कानां वारणं तदनुग्रहः अनुमानं द्विधं प्रोक्तं स्वार्थपरार्थभेदयोः स्वार्थं स्वानुमितेर्हेतुः परानुमितिकृत्परम् हेतुवद्धि यदा भासो हेतवो दूषिता मताः हेत्वाभासास्ततो ज्ञेया व्याप्त्यनुमितिरोधकाः अनेकान्तविरुद्धौ द्वा वसिद्धबाधितौ तथा सत्प्रतिपक्षितः पञ्च हेत्वाभासः प्रधानतः उपमानम् हेतुरुपमितेर्यः स्याद् उपमानं तदुच्यते शास्त्रोपयोगबाहुल्यात् प्रामाण्यं न जहाति तत् शब्दः
शब्दो यो हि यथार्थः स्यात् प्रामाण्यं भजते सदा। अन्यथा नैव प्रामाण्यं दुष्टशब्दादनर्थधीः। हरेर्गुरोश्च यः शब्दः प्रमाणं निखिलो मतः। तदुपदिष्टं सच्छास्त्रं प्रमाणं तत्कृतार्थकम्। संहिता ब्रह्मणात्मा यस्तथोपनिषदात्मकः। आरण्यकस्वरूपश्च वेदः प्रामाण्यभाग् भवेत्। शिक्षादीनां तदङ्गानां वेदरक्षाप्रयोजनम्। वेदपीडा भवेन्नूनं वैपरीत्यात् पदार्थयोः। इतिहासपुराणाभ्यां तस्मात् तदुपबृंहणम्। सदाचारेण शिष्टानां वेदार्थोज्जीवनं भुवि। सहजानन्ददेवस्य ब्रह्माक्षरगुरोस्तथा। अधिकारो न चान्यस्य वेदतात्पर्यनिश्चये। साक्षाद्वेदो भवेद्वाक्यं स्वामिनारायणप्रभोः। गुरुश्च पञ्चमो वेदस्तच्छब्दश्रेष्ठता ततः। वचनामृतशास्त्रं हि वार्ताश्च स्वामिनः शुभाः। गुरुचरित्रग्रन्थाश्च प्रस्थानत्रयमुच्यते। सिद्धान्तानुगमन्यत्तु सर्वथा साम्प्रदायिकम्। गुरुप्रमाणितं ह्येव प्रामाण्यपदवीं भजेत्। वेदे वेदान्तमन्त्रे सकलपरतया निश्चितं यत्परोक्षं प्रत्यक्षं तच्च ब्रूते। सहजलभतया स्वामिनारायणं यद् साक्षात् प्रोक्तं च तत्त्वं। श्रुतिगहनगुहागर्भितं ब्रह्मसंज्ञम्। तस्मात् प्रामाण्यपक्षे भजति परमतां सर्वशास्त्रेषु नित्यम्। शक्तिश्च लक्षणा चेति वृत्तिर्द्वेधा हि शब्दगा। शक्तिर्योगश्च रूढिश्च योगरूढिरिति त्रिधा। आप्तोक्तेर्व्यवहाराच्च कोशव्याकरणादितः। शक्तिग्रहो भवेन्नृणां विवरणादिभिस्तथा। लक्षणाशक्यसम्बन्धः शुद्धा गौणिद्विधा मता। शक्यतात्पर्यबाधे तु सम्बद्धार्थे प्रवर्तनम्। गवादिपदशक्तिस्तु धर्मविशिष्टधर्मिणी। धर्मः सास्नादिमत्वं स्यात् धर्मित्वं गोस्तदोच्यते। लौकिके वैदिके शब्दे भेदो विज्ञायते बुधैः।
वैदिके नियतोऽर्थः स्याल् लौकिके न तथा सदा। प्रत्यक्षादिप्रमाणेषु शब्दस्तु प्रमुखो भवेत्, यस्मादलौकिकार्थेषु शब्दान्यप्रसरो नहि। केवलमनुमानं तु परात्मसाधकं नहि, व्यभिचारादिदोषत्वं कार्यत्वादेर्न वार्यते। अतः शास्त्राश्रयो श्रेयान् अनुमानादलौकिके, जगत्कर्तृत्वबोधाय यक्षरे पुरुषोत्तमे। शास्त्रशब्दोऽपि नो सेव्यो गुरोराश्रयणं विना, गुरुमुखाच्छ्रुतं शास्त्रं सदर्थांस्तु प्रकाशयेत्। गुरुहरिबलं श्रेष्ठं शास्त्रवचो बलादपि, शास्त्रात्तु केवलात् क्वापि न ज्ञानं निश्चयः सुखम्। अतः शास्त्रं बलीयो न साक्षात् ब्रह्माक्षरात् गुरोः, नासत्याद् वारयेच्छास्त्रं गुरुस्तु वारयेत्ततः। प्रत्यनीकं भवेद् यद्धि प्रमायां करणं नहि, प्रमित्यनुगुणत्वे तु न तत्सङ्ख्यादुराग्रहः। अतोऽर्थापत्तिरित्यादेश चेत्सिद्धान्ता विरोधिता, तदा बोधोपयुक्तत्वात् पृथगुक्ता प्रमाणता। ख्यातिविमर्शः। भ्रान्तौ ख्यातिस्तु विज्ञेया चिदचित्ख्यातिसंज्ञका, प्रवृत्तिर्द्विविधा भ्रान्तेस्तस्मादेकान्तिको नहि। पञ्चीकारो भवेद्यत्र सत्कार्यतोपपद्यते, अचित्ख्यातिर्मता तत्र शुक्त्यादौ रजतादिके। ततो भिन्ने तु चित्ख्यातिर्वैपरीत्यं यदा भवेत्, यथात्मसु जडत्वादि चेतनत्वं जडेषु च।